प्रियप्रेक्षकाः, अत्राहं श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्धृतं चतुर्थं पद्यम् अवतारयामि। अर्जुनः उवाच कथं भीष्ममहं सङ्घ्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन। अथ श्लोकस्य अस्य पदच्छेदः कथं भीष्मम् अहं सङ्घ्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हौ अरिसूदन। अथ श्लोकस्य अन्वयः अर्जुनः उवाच हे भो अरिसूदन मधुसूदन अहं सङ्घ्ये पूजार्हौ भीष्मं द्रोणं च इषुभिः कथं प्रतियोत्स्यामि। अथ श्लोकस्य अस्य सारांशः। अस्मिन् श्लोके अर्जुनः कृष्णं प्रति इत्थं ब्रवीति भो अरिहन्त कृष्ण पूजनीयान् भीष्मद्रोणादीन् अहं बाणैः कथं योत्स्यामि। पूजनीयानां द्रोहं पादनं महापापमिति अर्जुनस्य अभिप्रायः। धन्यवादः।